ॐ अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सुमूत्रपुरीशं कुर्यात् न निष्ठीवेत् न विवसनस्नायात् गुह्यो वा येषोऽग्निः एतस्याग्नेरनतिदाहाय न पुष्करपर्णानि हिरण्यं वाधितिष्ठेत् एतस्याग्नेरनभ्यारोहाय न कोर्मस्याश्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः यहेतमग्निं चिनुते यवुचैनमेवं वेद इमानुकम्भुवनाशीषधेम इन्द्रश्च विश्वे च देवाः यज्ञञ्च नस्तन्वञ्च प्रजाञ्च आदित्यैरिन्द्रः सहसी दधातु आदित्यैरिन्द्रः सहनो मरुद्भिः अस्माकं भूद्भविता तनूनाहम् आप्लवस्व प्रप्लवस्व आण्डी भवजमा मुहुः सुखादीन् दुःखनिधनां प्रतिमुञ्चस्व स्वां पुरं मरीचयस्वायम्भुवाः ये शरीराण्यकल्पयन् ते ते देहं कल्पयन्तो मा च तेख्यास्मतीरिषत् उत्तिष्ठत मास्वप्त अग्निमिच्छध्वं भारताः राज्ञः सोमस्य तृप्ता सह सूर्येण सयुजोषसः युवा सुवासाः अष्टाचक्रा नवद्वारा
भगवदो तमुकुमि पादे की तनम भगवदो Nidama mani nidama mani nidama.